शिवाष्टकं स्तोत्र प्रभुप्राणनाथं विभुं विश्वनाथं जगन्नाथनाथं सदानन्दवाजां भवद्भव्यभूतेश्वरं भूतनाथं शिवं शङ्करं शम्भुमिशानमीडे गलेरुण्डमालं तनौ सर्पजालं महाकालकालं गणेशादिपालं जटाजूटगङ्गोत्तरलं शिवं शङ्करं शम्भुमिशानमीडे मुदामाकरं माकरं मण्डनं मण्डयन्तम् महामण्डलं भस्मभूषादरन्तम् अनादि यपारं महामोहमारम् शिवं शङ्करं शंभूमिशानमीडे वटाधोनिवासं महाट्टाटहासं महापापनाशं सदा सुप्रकाशम् गिरिशं गणेशं सुरेशं महेशं शिवं शङ्करं शं भुमिशानमीडे गिरीन्द्रात्मजा सङ्ग्रहीतार्थदेहं गिरौ संस्थितं सर्वदा पन्नगेहं परब्रह्म ब्रह्मादिभिरवन्द्यमानम् शिवं शङ्करं शंभुमिशानमीडे कपालं त्रिशूलं कराभ्यां ददानं पदाम्भोजनं रायकामं ददानं बलिवर्धमानं सुराणां प्रदानं शिवं शङ्करं शंभुमिशानमीडे शरच्चन्द्रग्राणन्त्रं गणानन्दपात्रम् त्रिनेत्रपवित्रं धनेशस्य मित्रम् अपर्णाकलन्त्रं सदा सच्चरित्रं शिवं शङ्करं शंभूमिशानमीडे हरं सर्पहारं चिताभोविहारम् भवं वेदसारं सदा निर्विकारम् श्मशाने वसन्तं मनोजदहन्तम् शिवं शङ्करं शम्भुमिशानमीडे स्वयं यप्रभाते नरशूलपाणे पठे स्तोत्ररत्नं त्विह प्राप्त्यरत्नम् सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्रैः स स्माराध्य मोक्षं प्रयाति इति श्री शिवाष्टकस्तोत्रं सम्पूर्णम् ॐ नमः शिवाय thank oh,